બધા બેઠા છે ને ત્યારે તો પણ એનો વિધિ છે. માતાજીને તમારે કે મને પહેલા એને જોવા જ નથી. માતાજી શું જોશે? સૌથી પહેલા ધાન્ય જોશે. જે નવ ધાન્ય આપણા હોય છે જેનાથી આપણે બધા પુષ્ટ થઈએ છીએ, એ ધાન્ય હશે, એની ઉપર કપૂર હશે, એનાથી માતાજીની હોય ને એ ગાયના દર્શનથી પુણ્ય થાય. આજે પણ સવારમાં દીકરીઓ, પતિવ્રતા નારી, બ્રાહ્મણ માતાજીને યાદ કરીને જે સંકલ્પ હોય એ બધું કરવાનું. બરાબર? અહીંયાથી જઈને લગભગ અડધી 1 કલાક સુધી અંદર વિધિ બધો થાપશે, ચાલશે. અને પહેલી વખત દરવાજો ખુલશે એ વખતે કપૂર આરતીથી, વૈદિક આરતીઓથી માતાજીની ત્યાં અમે આરતી ઉતારીશું અને પછી ધીમે ધીમે બધી વસ્તુઓ થશે. અને બધા દર્શન બધું થઈ જાય પછી માતાજીનું અન્નકૂટ ધરાવવામાં આવશે. ત્યાંથી ફૂલ ચોખા બદલાવી દો. કળશ છે આ થાળી સાથે. હા, આની અંદર આપણે શ્રીફળની બેલેન્સ છે. બેલેન્સ સીરીયસ વાંધો નહીં આવે. ઉતારી દેવાનું કેમ કે વધારે ભારે છે આ. ખાલી આમથી આમ તમે લેવા જવાનું પડે તો મારે બીજા 3 દિવસ કરવા પડે. પણ તમને ન બોલાવું, હું મારે પ્રાયશ્ચિત કરવું પડે. બરાબર? કાંઈથી કાંઈ ન થાય. બરાબર? હવે બીજા બધા બહાર જતા રહ્યો. એટલે જસુભાઈ એક બધા લઈ લે. તમે ફૂલ લેવાનો, ફૂલ લેતા હો. પેલા ફૂલ સાહેબ મહારાજ ફૂલ લાવ શાસ્ત્રી આગળ બેઠીએ. શાંતિ મોય પડ્યા ફૂલ લેતા આવશે છે. નથી, એ ફૂલ નથી. કોઈ નજીક ન આવતા, કોઈ નજીક ન આવતા, કોઈ નજીક નહીં.
कालौ संकीर्त्य चैत एवं गुण विशेषण विशिष्टायां तस्यां शुभ अनुग्रता अवाप्यर्थम समस्त ग्रामजन भक्तजन देशजन प्रतिनिधिभूतः गोत्रोत्पन्नः अत्रिगोत्रोत्पन्नः त्रिप्रवरान्वितः शुक्लेजुर्वेदान्तरशाखाध्यायिनः पण्ड्योपावः अजय शर्मा अहम् ग्रामजनस्य समस्तस्य आदि सकल अरिष्ट निवृत्ति पूर्वकं सकल सुख सौभाग्य क्षेम सुभिक्ष धन धान्य ऐश्वर्य पुत्र पौत्र सिद्धये धर्मार्थ काम मोक्ष रूप पुरुषार्थ चतुष्टय प्राप्तये प्रासाद प्रतिमा संपादन कर्मणि साहाय्य कर्तॄणां समस्त भक्ता देव कला तेजो अभिवृद्ध्यर्थम देवता प्रीत्यर्थम समस्त नारायण विष्णु शक्त्यादि देवता प्रीत्य प्राण प्रतिष्ठाख्यं कर्म सांगोपांगमः करिष्ये तदंगत्वेन गणस्तवं ज्येष्ठराजं ब्रह्मणारणं शृण्वन्नोतिभिस्सेदसादनम् ओम भूर्भुवः स्वः गणपतये नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि गणपति खोली પછી અંદર મૂકી દો ઓમ ભૂર્ભુવः स्वः प्राण प्रतिष्ठा मंत्रस्य ब्रह्मा विष्णु रुद्राऋषयः यजुस्सामानि छन्दांसि परव्यायाम् अपोः प्राणस्य देवता आं बीजं ह्रीं शक्तिः द्रौं कीलकं प्रतिमायां ज्ञानबाय मातुः प्रतिमायां प्राण प्रतिष्ठायां विनियोगः इदानीम् आत्मनिन्यासान् कुर्यात् स्वयम् आत्मनिन्यासान् कुर्यात् ओम रुद्रयस्सामछन्देभ्यो नमः मुखे क्रियाम् अन्वयवपुः प्राणरूपायै देवतायै नमः हृदये आं बीजाय नमः गुह्ये परं प्रक्षाल्य ह्रीं शक्त्यै नमः पादयोः ॐ कीलकाय नमः सर्वाङ्गे हस्तं प्रक्षाल्य एवं देवे न्यासान् कुर्यात् ॐ देवे पुरुषं स्वीकरोतु ॐ ब्रह्म विष्णुरुद्रेभ्यो नमः शिरसि ऋक् नमः मुखे ॐ क्रियामयवपुः प्राणाख्यै देवतायै नमः हृदये ॐ आं बीजाय नमः गुह्ये ॐ ह्रीं शक्त्यै नमः पादयोः ॐ क्रौं कीलकाय नमः सर्वाङ्गे ततः आत्मनितः परं देवे षडङ्गन्यासः देवमूर्तिषु ॐ अं खं गं घं गं आं पृथिव्यप्तेजो वायुमाकाशात्मने अङ्गुष्ठाभ्यां नमः हृदयाय नमः ॐ इं चं छं जं जं यं णिं शब्दस्पर्श रूप रस गंध तन्मात्रणे नमः तर्जनीभ्यां नमः शिरसे स्वाहा ॐ उं तं ठं डं णं उं श्रोत्रत्वक् चक्षुर्जिह्वा प्राणात्मने मध्यमाभ्यां नमः शिखायै वषट् ॐ ऐं तं थं दं धं नं ऐं वाक्पाणिपादपायुपस्थापने अनामिकाभ्यां नमः कवचाय हुम् ॐ आं पं फं बं नमः अस्ताय फट् ॐ भूर्भुवः स्वः इदानीं हृदये दत्त्वा प्राणप्रतिष्ठां कुर्यात् ॐ आं ह्रीं क्रों अं वं शं शं सं हं णं क्षं हं सः सपरिवार इह प्राणः ॐ आं ह्रीं क्रों अं यं रं लं वं शं शं सं हं णं क्षं हंसः सपरिवारस्य नानकाय मातुः देव्याः
जीवाहसीता आं ह्रीं क्रों अं यं रं लं वं शं शं भं णं शं सः सपरिवारस्य नानवाय मातुः देव्याः सर्वेन्द्रियाणि ॐ अं ह्रीं क्रों यं रं लं वं शं शं सं हं णं शं सः सपरिवारस्य नानवाय मातुः वाङ् मनश्चक्षुश्रोत्रजिह्वा घ्राणानि पापानि पायुपस्थप्राणाः इहाय गत्य सुखं चिरं तिष्ठन्तु स्वाहा अस्यै प्राणाः प्रतिष्ठन्तु अस्यै प्राणाः शरन्तु अस्यै देवत्ववर्चायै मामबीजं धात्वा ॐ भूर्भुवः सुवः आदौ सूर्यं प्रार्थयेत् ॐ भूर्भुवः सुवः ॐ ब्रह्म अग्नये ॐ कृते रवये नमः रविम् आवाहयामि स्थापयामि मधुनी विश्वेभ्यो देवेभ्यो नमः विश्वान् देवान् आवाहयामि स्थापयामि सूर्या चन्द्रमसाभ्यां नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि सूर्यमालौ दक्षिणे तच्चक्षुर्देव महिलां पुरुषा चक्रमुचरदा सुषेम सरदा शतं जीवेम सरदा शतको शृणुयाम सरदा शतं प्रणवाम सरदा शतमदीनास्याम सरदा शतं भूयस्य सरदा सदात ॐ हरिः ॐ मा मधुवाता हृदायते मधुसरन्ति सिन्धवः माभिर्नः सन्तोषति मधुरकमुदोषसो मधुमत्तमिवग्गो रजः मधुरस्तु नः पिता मधुमानः परस्पतिर्मधुमाव् अस्तु सूर्यः मधुर्गावो भवन्तु नः ॐ भूर्भुवः सुवः पंचदश संस्कार सिद्ध्यर्थम पंचदश प्रणवावृत्ति करिष्ये 15 વખત આપણે બધાએ સાથે મળીને ઓમકાર કરવો છે सन्निहिता भव सन्निरुद्धा वरदा भव क्षमस्व सान्निध्यं गुरु गुरु स्वाहा स्वामिन्देव जगन्नाथ देव गच्छ सान्निध्यं गुरु गुरु हरिः ॐ मनोज्योतिर्गदामार्यस्य देहसदे विश्वे देवा सह्यमादयन्तावो प्रसिद्धः सपरिवारायै नानदेव्या सुप्रतिष्ठिताः वरदाः तदंगत्वेन मातुः षोडशोपचार पूजाराधना सनः पर सतति दुर्गाणि विश्वानावेव सिन्धन्तु ऋतात्यग्निः ॐ भूर्भुवः सुवः दुर्गा स्वरूपायै नानदेवमात्रे नमः ध्यायामि ध्यानं समर्पयामि स्वागतं व्याहरामि अक्षतैः सह अर्घ्यं ग्रहाण देवेश गन्धपुष्पफलान्वितं सहिरण्यं ददामि अर्घ्यं ग्रहाणितमर्घ्यं मुखाम्बुजे आचमनीयजलं समर्पयामि स्नानीयजलं समर्पयामि अथ प्रोक्षये चन्द्राभिरन्मयीं लक्ष्मीं जातवेदो महावः ताम आवः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विद्येयां गामस्वं पुरुषानः अश्वपूर्वां रथमत्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहरे
चन्द्रां प्रभासां यशसा जगन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्न नश्यतां त्वां नृणे आदित्यवर्णे तपसो निजातो वनस्पतिस्थो वृक्षोर्बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मामदेव सखा कीर्तिश्च महिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं मूर्तिं ददातु मे शुद्धिभासां बलापुष्टां करेश्रेणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियम् चन्द्रां प्रभासां यशसा जगन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्न नश्यतां त्वां नृणे आदित्यवर्णे श्रियं मनसा काममाकुतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीशैलां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि चिक्लिवासमे गृहे निजदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यस्करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनभगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्यु स्वानविन्देयं पुरुषाणाम् वस्त्रं च समर्पयामि ॐ विवासवासात् फलेन आगामि बुद्धि ॐ दूरसुदुर्मनोरासि वयं धूर्वामः मनस्पतिसोत्पन्नो गन्धाढ्यो धूपमुत्तमः आग्नेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाग्रापयामि प्रत्यक्षदीपकं सन्दर्शयामि ॐ भूर्भुवः सुवः सिद्धेभ्यः स्वजातवेदो भग्ननिर्वृतिं मम पशुदुष्टमह्यमावहरीपनं चरितोदश साज्यं च वर्तिसंयुक्तं वह्निनानि वर्तं मया क्रीडानमलं देवं त्रैलोक्यविरापः ॐ भूर्भुवः सुवः दीपकं च सन्दर्शयामि ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा कृपया परिगृह्यताम् ॐ भूर्भुवः सुवः तां फूलं च समर्पयामि ॐ भूषण च समर्पयामि माताजी हमारा एक रुमाल है हमारे हाथ में देखो अरे શું કરવા બંધ કરી ચાલુ કરો શાસ્ત્રી તમારો તમે આ બધું શું કરો છો શાસ્ત્રી આ ધુમાડો બહુ થાય થઈ ગયો થઈ ગયો हो गया आपका अरे हो गया भाई શાસ્ત્રી जी તમે થોડા સાઈડમાં રહો આપણે સીધી વાંચડી ને દઈશું તમે ઓમ જોજો તમે
તમારા ત્રીજા મોહન નામ દે યસ્યા ઓર નામ ન્યાહ દીકરા દીકરી નામ દે યસ્યા સમેષામ સર્વેષામ નામ નક્ષત્ર નામ રાશિ નામ ગ્રામ हाथ लो गतवती सवितराधिपत्यै पयस्पतिरन्तिराय तन्नो लक्ष्मी प्रचोदयात् ॐ कात्यायनायात् ॐ भूर्भुवः सुवः आरती લઈ લ્યો તમે બધા બોલો નાનભાઈ ફોટો નથી પાડવા દેતો નથી બોલતો चलो મંત્રી સાહેબ એક થાળી હોય તો જરા કાઢો એક ડીશ જેવું છે. હા બોલો ભાઈ એ પેટી લઈને આપણે પ્લીઝ મને પેટી દેખાય છે હાથથી જુઓ આ નોંધાઈને પકડ્યા બોલ્યો બીજું આ હાથો હાથ કેવો હોય
ફટાફટ બહાર નીકળજો. જે થયું એ સરસ થયું, સારું થયું છે. એવું વિચાર વિશ્વાસ તમારી જેવી જ શુદ્ધિ અમારી હતી અને એ બ્રહ્મચર્ય મોબાઈલ લાઈટ નો થોડો ખાલી મોબાઈલ જ મોબાઈલ માં બે મિક્સ કરી દે પણ લાઈટ મોબાઈલ માં લઈ લીધા અડી પડી ગયો ટોટલ ભાઈ આપણા રાશિક બોલો બોલો